अथ श्री विश्वनाथास्तकम् गङ्गातरङ्गरमणीयजटाकलापम् गौरी निरन्तर विभूषित वाम भागम् नारायण प्रियमनङ्ग मदापहारम् वाराणसीपुरपतिं भज विश्वनाथम् वाचाम गोचरमनेकगुणस्वरूपम् वागीश विष्णुसुरसेवित पादपीठम् वामेन विग्रहवरेण कलात्रवन्तम् वाराणसीपुरपतिं भज विश्वनाथम् भूताधिपं भुजगभूषणभूषिताङ्गम् व्याघ्राजिनाम्बरधरं जटिलं त्रिनेत्रम् पाशाङ्कुशाभयवरप्रदशूलपाणिं वाराणसीपुरपतिं भज विश्वनाथम् सीतांशुशोभितकिरीटविराजमानम् भालेक्षणानलविशोषितपञ्चवाणम् नागाधिपारचितभासुरकर्णपूरम् वाराणसीपुरपतिं भज विश्वनाथम् पञ्चाननं दुरितमात्तमतङ्गजानां नागान्तकं दनुजपुङ्गवपन्नगाना दावानलं मरणशोकजराटवीनां वाराणसीपुरपतिं भज विश्वनाथम् तेजोमयं सगुणनिर्गुणमद्वितीया मानन्दकन्दमपराजितमाप्रमेयम् नागात्मकं सकलनिष्कलमात्मरूपम् वाराणसीपुरपतिं भज विश्वनाथम् रागादिदोषरहितं स्वजनानुरागं वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यशुभगं गरलाभिरामम् वाराणसीपुरपतिं भज विश्वनाथम् आशां विहाय परिहृत्य परास्य निन्दां पापे रतिं च सुनिवार्य मनः समाधो आदाय हितकमलमध्यगतं परेशं वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपते हस्तवनं शिवास्य व्याख्यातमस्तकमिदं पठते मनुष्यः
विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं समप्राप्य देह विलये लभते च मोक्षम्। विश्वनाथास्तकम् इदं यः पठेक्षिवसन्निधौ शिवलोकम् अवाप्नोति शिवेन सह मोदते। इति श्री महर्षि व्यास प्रणीतं श्री विश्वनाथास्तकं संपूर्णम्।